परब्रह्मणा स्वामिनारायणेनेह साक्षादेवावतीर्य च ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा सत्सङ्गस्यास्य विज्ञानं मुमुक्षूणां भवेदिति शास्त्रं सत्सङ्गदीक्षेति शुभाश्रयाद् विरच्यते ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च सुगुरो सङ्गः सच्छास्त्राणां तथैव च ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणं कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा दीक्षेति दृढसङ्कल्पः सश्रद्धं निश्चयोचलः सम्यक् समर्पणं प्रीत्या निष्ठाव्रतं दृढाश्रयः ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय